अर्जुनं वाच एवं सततयुक्ता ये भक्ता स्वं पर्युपासते ये चाक्षरमव्यक्तं तेषाङ्के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते ते युक्ततमो मतः। एकक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वस्वमचिन्तं च कूटस्थमचलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः एकान्तमहादेवा सर्वभूतहिते रताः येषोऽधिकनरशेषम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देवबुद्धिरवाप्यते हेतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः आत्मन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चरात्मानः मय्यावेशितचेतसाम् मय्येव मनः दस्व मयि बुद्धिं च निश्चयः निवसिष्यस्य मय्येव अधोगतसंश्रयः अधचित्तं समादातुं न शक्नोषि मयि स्थितम् अभ्यासयोगेन ततो विच्युतं धनञ्जयः अभ्यासेभ्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं कथं कुर्यादात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाज्ञानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेषः सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समसुखसुखः शमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकान् द्विजते च यः हर्षामर्षभयोद्वेगैर्युक्तो यस्य च मे प्रियः अनपेक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न रुष्यति न द्वेषति न शोचति न काङ्क्षति शुभाशुभपरित्यागी अतिमानः स मे प्रियः समशत्रौ च विद्वेषः तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी समुत्सुको येन केनचित्